उक्था यातमश्विना स्वश्वा गिरो दस्रा जुजुषाणा युवाकोः। हव्यानि च प्रतिभृता वीतं नाः प्रवामुन्धांसि मद्यान्यस्तुररं गन्तं हविषो वीतये मे। तिरो अर्यो हवनानि श्रुतं नाः प्रवां रथो मनोजवायियर्ति तिरो रजांस्यश्विना सतोजीः। अस्मभ्यं सूर्यावसूयानः अयं हयद्वां देवयाभुवद्रीरोध्वो विभक्ति सोमसुद्युपभ्याम्। आवल्गो विप्राववृतीतहव्यैः चित्रं वयद्वां भोजनं वस्तिन्यत्र ये महिष्मन्तं वियोतम्। यो मानं दधते प्रियः सन् उदत्यद्वां दुरते अश्विना भूत्यवानाय प्रतीत्यं गविर्धे। अधियद्वर्तयितवोऽधिधत्तः उदत्यं भुज्यमश्विना सखायो मध्ये जहुर्देवादः समुद्रे। दिदें पर्णधरावायो दिवाकोः कृताय चिज्जसमानाय शक्तमुपश्रुतं तयमे हूयमाना। यावज्ञामपिन्वतमपो न स्थर्यं यच्छक्तस्विना सजीभिः। येन सयारुर्जरते सूक्तैरग्रे बुधानपुरसां सुमन्माः। विरातं वर्धदज्ञापयोभिर्यूयं पात स्वस्तिभिः सदा नः। आवां रसो रोदसी मद्वधानो हिरण्ययो वृषभिर्यात्वस्वैः। धृतवर्तनिः पविभिरुचानयिषां वोढानृपतिर्वाजिनीवान्। तव प्रधानो अभिमन्तभूमा त्रिबन्धुरो मनसा यादुयुक्तः। विशो ये न गच्छथो देवयन्तीः पुत्रा चिद्याममश्विना दधाना। स्वस्वा यशसायातमर्वाग्दस्रा निधिं मधुमन्तं पिबातः। विवां रसो बद्ध्वा आयादमानोऽन्तां दिवो बाधते वर्तनिभ्याम्। दिवो श्रियं परियोषा मृणीतसूरो दुहिता परितज्ञायाम्। यद्देवयन्तमवधस्वजीभिः परिघ्रन्तमो मनाभां प्रयोगात्। यो हस्य वां दधिरावस्तपुस्रारथो युजानः परियाति भक्तिः। तेन नः संयोरुषसो न्यश्विनावहतं यज्ञे अस्मिन्। नरा गौरेव विद्युतं तृषाणास्माकमद्यसमनोपयातम्। रुद्राहिवां पतिभिर्भवन्ते मन्ये नियमन्दे भयन्ताः। युवं भुज्यमवविद्धं समुद्रमुदोहधुरर्णसो अश्रीधानैः। अतत्रिभिरश्रमैरव्यथिभिर्दंसनाभिरश्विना पारयन्ता। मे हवमाहृणुतं युवानायाशिष्टं भक्तिरश्विनाविरावत् धत्तं रत्नानि जरदं च सूरीन् यूयं पात स्वस्तिभिः सदा नः। आविश्ववाराश्विनागरं नः प्रस्थानमवाजिवां पृथिव्याम् असो न वाजी सुनवृष्टो सादायत्तेन त्रिशक्तिसावां सुमतिश्च निष्ठातापि घर्मो मनुषो दुरोणे। यो वां समुद्रान् सरितः पिबर्ते तद्वाचिन्न सुयुजायुजानः। यानि स्थानान्यश्विना दधारे दिवो यह्वीष्वोषधीषु भिक्षु। पर्वतस्य मूर्धनि सरन्ते सञ्जनाय दादुषे वहन्ता। निष्टं देवावोषधीष्वप्सु यद्योग्याः पुरोनिरत्नादतौ या अस्मे अनुपूर्वाणि चक्षुर्युगानि ध्रुवांसादिदस्विना पुरोण्यभिब्रह्माणि रक्षाते ऋषीणाम्। प्रयातं वरवाजनायास्मे वावस्तु सुमतिश्च निष्ठा। यो वां यज्ञो नासत्याह विष्मान् ब्रह्मादमयो भवाति। उपप्रयातं वरवामदृष्टविमा ब्रह्माण्डिरिच्यन्ते युवभ्याम्। इयं मनीषा इयमश्विना गीरिमां सुवृत्तिं वृषणायुषेताम्। इमा ब्रह्माणि युगयोन्यर्मन्यूयं पात स्वस्तिभिः सदा नः। अपस्वसुरसो नग्जीहीते ऋणक्ति कृष्णेरारुराजपन्थाम्। अश्वामघागो मघावां गुरे मजिवानक्तं सर्वमस्मद्यूयोतम्। उपायानं दादुरेमत्तायरसेन वाममश्विनावहं युतमस्मदनी राममीवां दिवानक्तं माध्वीरासीसाम्नः। आवां दशममस्यां योष्टौ सुम्नायवो वृषणो वर्तयन्तु। स्यूमगभस्तिमृतयुग्भिरश्वैरास्वीना वसुमन्वं वहेथाम्। यो वां रथो नृपती अस्ति वोढात्रिबन्धुरो वसुमान् उस्रयामा। आनयेनाना सत्योपयातमभियद्वां विश्वस्योजिगादि। विपञ्च्यमानं जरसो मुमुक्तं निवेदवाबूहसुरासुमस्वमम्। निरंहसस्तमसस्पर्तमद्रिं निराहुरं श्रीधिरेधातमन्तः। इयं मनीषा इयमश्विना गीरिमां सुवृत्तिं वृषणायुषेथाम्। इमा ब्रह्माणि युवयोन्यग्मन्यूयं पात स्वस्तिभिः सदा नः। आगोमतानादध्यारथेनाश्वावरा पुरुश्चन्द्रेण जातम्। अभिवां विश्वानियुतः सचन्ते स्पार्हया श्रिया तन्वा सुभाना। आनो देवेभिरुपयातमर्वाक् सजोषसा सत्यारथेन। युवोर्हिणः सख्या विद्यानि समानो बन्धुरुतकस्य वित्तम्। उदस्तोमासो अश्विनोरबुध्रञ्जामि ब्रह्माण्युषसस्य देवीः। आविवासं रोदसी जज्ञे मे अच्छाविद्रोणा सत्या विभक्ति। विचेदुच्छं च शिरामुराधः प्रभां ब्रह्माणि कारवो भरन्ते। ऊर्ध्वं भानुं सविता देवो अश्रेद्बृहदग्नयः सविधा चरन्ते। आपस्तादान्ना सत्या पुरस्तादाश्वीनायातमधरादुदक्तात्। आविश्वतः पाञ्चजन्येन राजायूयं पात स्वस्तिभिः सदा नः। अचारे परमस्पारमस्य प्रतिस्तोमं देवयन्तो दधानाः। पुरुदन्ता पुरुतमा पुराजमर्त्याहवते अश्विनागीः। न्युप्रियो मनुषस्सारिहोतानासत्यायो यजते वन्दते च। अश्नीतं मध्वो अश्विनागुपाणावां गोचे विदधे रुप्रयस्वान्। अयेव यज्ञं पदामूराणा इमां सुवृक्तिं प्रेरणायुरेधाम्। ेव प्रेषितो वामबोधिप्रतिस्तोमैर्धरमाणो बलिष्ठः। पत्यावह्नीगमतो विधं नारक्षोहणा संभृता वेलुपाणि। समन्धांस्यग्मदमत्सराणि मानो मध्येष्टमागतं शिवेन। आपश्चादान्ना सत्या पुरस्तादाश्वीनायातमधरादुदक्तात्। आविश्वतः पाञ्चजन्येन राजायूयं पात स्वस्तिभिः सदा नः। इमामूपां दिविष्टय उस्राहवन्ते अश्विना। अयं वामह्वेव ते सजीवसू विषं विषं हि गच्छतः। इमं चित्तं ददधर्भोजनं नराचो देवां सूनृतावते। अर्वाग्रथं समानसा नियच्छतं पिबतं सोम्यं मधु। आयातमुपभूषतं मध्वः पिबतमश्विना। दुग्धं पयो वृषणाजेन्यावसूमानो मध्यष्टमागतम्। अश्वासो ये वामुपदासुतो गृहं युवां दीयं जीविद्धरा। क्षोजभिर्नराये विरश्विना देवाजातमस्मयू। अधारयन्तो अश्विना वृक्षस्तरन्तसूरयाः। आयं सतो मघवद्भ्यो ध्रुवं यशश्छर्दिरस्मभ्यं नासत्या। प्रये ययुरविकासो रथायिव नृपातारो जनानाम्। उदस्वेन समदासूषु पुनरभुतक्षीयन्ति सुक्षीणिम्। गावो दिविजातेनाविष्कृण्वानामहिमानमागात् अपद्युहस्तमा आवरदुष्टमङ्गीरस्तमापत्या अलीकः महेनो अद्य सुविराज बोध्युषो महे सौभगाय प्रयन्धि चित्रं विरयं यशसं देह्यस्ते देविमर्तेषु मानुविश्वपश्यम् एते त्ये भानवो दर्शकायाश्चित्रा उषसो अमृता सागुः जनयन्तो देव्यानि प्रदान्या पृणन्तो अन्तरिक्षाभ्यस्तुः वेदास्यायुजानापरागात् पञ्चक्षितीर्परिसद्यो जीगाति अभिपश्यन्ति मयुना जनानां दिवो दुहिता भुवनस्य पत्नी वाजिदेवती सूर्यस्य योराचित्रामघाराजयीषेमसूनाम् निषिष्टुता जनयन्ति महोन्युरावुच्छदिवह्निभिर्गृणाना प्रतिद्युतानामरुषासो अस्मास्तित्रादृश्रन्मृषसम्पहन्तः जाति शुभ्रा विश्वविशारदेन दधातिरत्नं विधते जनाय सत्या सत्येभिर्महती महद्भिर्देवी देवेभिर्यजता यजत्रैः रुजदृढानि ददुसूयानां प्रतिकामपुषसं वावसन्त नो नो गोमद्वीरवद्देहि रत्नमुषो अश्वावत्पुरुभोजो अस्मे मानो बर्हिः पुरुषदा निलेकर्यूयं पात स्वस्तिभिः सदा नः ज्योतिरमृतं विश्वजन्यं विश्वानः सविता देवो अश्रेत् रत्वा देवानामदनिष्टचक्षुराविरकर्भुवनं विश्वमुषाः रमे पन्था देवयाना अदृश्रन्नमद्धन्तो वसुभिष्कृतासः अभूजुगेतुर्वृतपुरस्तात्प्रतीत्यागादधिहन्येभ्यः आनीदानि बहुलान्यासन्या प्राचीनमुदिता सूर्यस्य ततः परिचारयी वाचरन्त्युषो ददृक्षेण पुनर्यतीव तजिद्देवानां दधमाद आसन् वृदाभारः कवयः पूर्यासाः गूढं ज्योतिः पितरो अन्वविन्दन् सत्यमन्त्राजनयन्नुषासम् समानभूर्वे अधिसङ्गदासः सञ्जानतेन यतन्ते मिहस्ते ते देवानां नवीरन्ति व्रतान्यवर्धन्तो वसुभिर्याजमानाः प्रचित्वा सोमैरीलते वसिष्ठा वृषद्बुधस्तु भगे दुष्टुवांसाः गवां नेत्री वाजपत्न्येन भुक्षोरस्तु जाते प्रथमादरस्व येषा नेत्री राधसस्फूर्तानामुच्छन्ती ऋभ्यते वसिष्ठैः दीर्घश्रुतं रयिमस्मे दधानायूयं पात स्वस्तिभिः सदा नः। उपोरुवृतेयुरन्नयोषा विश्वं जीवनं राजवन्ती जराजी अभूरग्निस्वविधेमानुषाणामगर्जोर्बाधमानातमांसि विश्वं प्रतीतिप्रदाहुदस्थाद्रुसद्वासो बिभ्रति शुक्रमस्मैत् हिरण्यवर्णा सुहृदीगसन्भृगवां माता नेत्र्यह्नामरोचि देवानां चक्षुः सुभगावहन्ती श्वेतं नयन्ती सुहृदीकमश्वम् उषारवर्यरतिभिर्यक्तारित्रामघाविश्वमप्रभूता अन्ति वामाधूरे अमित्रमुच्छोर्वीं गव्योतिमभजं गृहीणः यावयद्वेषावरावसूनि चोदय राधो गृह्णते माघोनि अस्मे श्रेष्ठेभिर्भानुभिर्विभाह्यो देमित्रतिरन्तीरायोः इषं च नो दधाति विश्ववारे गोमदस्वा भद्रवतराः यान् पारिवो दुहितर्वर्धयन्त्युरसुराते महिषाः आस्मासु धारयिमृष्टं बृहन्तं यूयं पात स्वस्तिभिः सदा नः विश्वयन्ते उतो अर्वाचा बृहदालहे रक्षि प्रतीषीमद्निर्दरते समिद्धः प्रतिविप्रासो मतिभिर्गृणन्ताः उषायाः दिज्योतिषाबाधमाना विश्वानां सुदुर्यापदेवी एताभूत्याः प्रत्यादृशन् पुरस्ताज्योतिर्यच्छन्ति विभातीः अजीरन् सूर्यं यज्ञमग्निमापासीनं तमो अगाधजुष्टम् अथेरिवोदुहितामघोनी विश्वे पश्यन् विभाति आस्थाद्रथं स्वसया युज्यमानमायमस्तादस्युतो वहन्ति प्रतिवाद्यसुमनसो वहन्तास्माकासो मघवानो वयं च विलायध्वमुरसो विभातीर्यूयं पात स्वस्तिभिः सदा नः यूषावः पथ्या आजनानां पञ्चक्षितीर्मानुषीर्बोधयन्ति संवृद्धिरक्षभिर्भानुमश्रेद्विशो रोदसी चक्षरावः जञ्जते दिवो अन्तेष्वक्तोऽन्विशोमयुक्ता वृषभो यदम्बे तं ते कामस्तमावर्तयन्ति ज्योतिर्यच्छन्ति सवितेव बाहू अभूजुषा इन्द्रसमामघोऽन्यजीरणसुविराजश्रवांसि दिवो देवी दुहिता दधात्यङ्गीरस्तमा सुकृते वसूनि रामजुषो राधो अस्मभ्यं रास्त्वया वस्तोतृभ्यो अरदो गृणाना। यान्त्वाजज्ञुर्वेषभस्यारवेण निदृढशरदो अद्रेरौर्णोः देवं देवं राधसे चोदयन्त्यस्मद्र्यक्सूनृता ईरयन्ति युच्छन्ती नः सनये धियो धायूयं पात स्वस्तिभिः सदा नः रतिस्तोमेभिरुषसं वसिष्ठा गीर्भिर्विप्रासप्रसमाबुद्धन् विवर्तयन्ती प्रजसी समन्ते आविष्कृण्वतीं भुवनानि विश्वा एषास्यानन्दमायुर्दधाना गूढ्वीतमो ज्योतिषोषा अबोधि अग्रयेषि युवतिरग्रयाणा प्राचीकितत्सूर्यम् यज्ञमग्निम् अश्वावतीर्गोमतीर्न उषासो वीरवतीः सदमुच्छन्तु भद्राः घृतं दुहाना विश्वतः प्रपीता यूयं पात स्वस्तिभिः सदा नः भद्रं नो अपि वातयमनाः। हरिः ओम्। प्रत्योपरस्यायत्योच्छन्ति दुहिता दिवः अपो महिव्ययचक्षसे तमो ज्योतिष्कृणोति सूररीः सृजते सूर्यस्सदां बुद्ध्यं नक्षत्रमर्जिवत् परेरुषोऽव्युषिसूर्यस्य जलं भक्तेन गमेमहि प्रतित्वादुहितर्दिवमुषो जीवाभृस्महि यावहसि पुरस्पार्हं वनन्वतिरत्वन्नदासुषेमयाः उत्सन्तीया कृणोषि मम्भरामहे प्रक्षीरे विश्वदृशे तस्यास्ते रत्नभाजजीवने वयं श्याम मातुर्न सूनवाः तच्चित्रं राधाभयोषो यद्दीर्घश्रुतमम् यत्ते दिवोदिहितर्मर्तभोजनं तद्रास्वभुरजामहै तव सूरिभ्यो अमृतं वरत्वरं वाजान् अस्मभ्यं गोमदः योदयित्रीमघोरः सूनृतावद्युषावुत्सरवश्रियाः इन्द्रावरुणादिवमध्वराय नो विशेषणाय महिधर्म यच्छतम् दीर्घप्रायद्युमनियोपनुष्यति वयं जायेमृतनासुदोर्भ्याः सम्राडन्यस्वराडन्य उच्यते वां महान्ताविन्द्रावरुणा महावसु विश्वे देवासः परमे व्योमनिदं वृषणासं दधो अन्भवां खान्यदृन्दमोजसा सूर्यमैरयतं दिवि प्रभुम् इन्द्रावरुणामदे अस्य मालिनो पिन्वरमभितः पिन्वसन्धियाः युवाविद्युत्समृतनासुबन्धायो युवां क्षेमस्य प्रसवे विनज्ञवः ईशानामस्म उभयस्य कारवलिन्द्रावरुणासवाहवामहे। इन्द्रावरुणाय चक्रधुर्विश्वा जातानि भुवनस्य मन्मना। क्षेमेण मित्रो वरुणन्तु पश्यति मरुद्भिरुग्रः शुभमन्ययीयते। महेशुल्काय वरुणस्य नुत्विषमोजो विमाते भुवनस्य अजामि मन्यस्वदयन्तमादिरद्दभ्रेभिरन्यः प्रवृणोति भूयसा। न समं वो न दुरिताधिरद्यमिन्द्रावरुणानतपः कुतश्चन। यस्य देवा गच्छथो भीतो अध्वरं न संवर्तस्य नरते परिहृतिः। अर्वाङ्गराजैर्येनावसागरं शृणुमहं यदि भेजुदोरथः। युवोर्हि सख्यमुरवायाप्यं मार्दीकमिन्द्रावरुणानि गच्छतम्। अस्माकमिन्द्रावरुणाभरे भरे पुरोजोधा भवतं पृष्ठोजसा। यद्वां भवन्तमुभये अधस्मृतिनरस्तोकसगराजस्य साधिषु। अस्मेन्द्रो वरुणो मित्रो अर्घवाद्युम्नं गच्छन्तु महिधर्म सप्रदाः। अभद्रं ज्योतिरजीतेर्वृथावृथो देवस्य श्लोकं सवितुर्मनामहे। युवान्नरापश्यमानादाप्यं राजानव्यन्तः पृथुपर्शवोयोः। दासा च वृत्ता हतमार्याणि च सुदासमिन्द्रावरुणावसावतम्। यत्रा नरः समयन्ते यद्ध्वजो यस्मिन् राजा भवति किञ्चन प्रियम्। तत्रा भयं देवुवरा सदृशस्तत्रा इन्द्रावरुणाधिमोचरम्। सम्भूम्या अन्ताध्वजिरादृक्षतेन्द्रावरुणाधिघोष आरोहत्। हस्तर्जनानामुपमामलादयोर्वागवसावनश्रुतागतम्। इन्द्रावरुणावधनाभिरप्रतिभेदं वन्वन्ता प्रसुदासमावतम्। ब्रह्माण्येकां शृणुतं हवीमनि सत्यादृत्सु नाम भवद्पुरोहितिः। इन्द्रावरुणाभ्यादवन्ति माघान्ययो वरुणावरादयः। युवं हिमस्व उभयस्य राजरोधस्मानोपतं पार्ये दिवि। युवां भवन्त उभयायशिष्मिन्द्रं जवस्वो वरुणं च साधये। तत्र राजाभिर्दशभिर्निबाधितं प्रसुधा समावतं तृत्सुभिः सह। तदराजानः सविता अयज्जवः सुदासमिन्द्रावरुणानयूयुधुः। सत्यानृणामत्मसदामुपस्तुतिर्देवाये राम भवन्ते बहूरिषु। दासराज्ञे परियत्ताय विश्वतः सुदासामिन्द्रावरुणावशिक्षरम्। श्रित्यञ्च यत्र नमसा कपर्दिनो धिया धीमन्तो असपन्तदृत्सवः। वृत्तान्यन्यः समिधेषु जिघ्नते व्रतान्यन्यो अभिरक्षते सदा। हवामहे सुभृक्तिभिरस्मे इन्द्रावरुणा शर्म यच्छतम्। अस्मे इन्द्रो वरुणो मित्रो अर्यमा द्युम्नं यच्छन्तु महि शर्म सप्रथाः। अभद्रं ज्योतिरजीतेर्वृथो देवस्य श्लोकं सवितुर्मनामहे। आवाराणावध्वरेव हृत्यां हव्येभिरिन्द्रावरुणानमोभिः प्रवां घृताची बाह्वोदधानापरित्मना विषुरूपाधिगाति युवो राष्ट्रं गृहलिन्द्रजौल्यौ सेतुभिरनजुभिः परिणो हेलो वरुणस्य विद्या उरुं न इन्द्रः कृणवदु लोकम्। कृतन्नो यज्ञं विदधे सुदानुं कृतं ब्रह्माणि सूरिप्रशस्ता। उभोरयद्देवयूरो नये प्रणस्वार्वाभिरूतिभिस्तिरेतम्। अस्मे इन्द्रावरुणा विश्ववारं रयिं धत्तं वसुमन्तं पुरुक्षणम्। प्रजादित्यो अवेदाविनात्रिविदासूरोदयते वसूनि। इयमिन्द्रं वरुणमष्टमेघे प्रावत्तोकेतनहेतुजाना। सुरत्नासो देववीतिङ्गमेव यूयं पात स्वस्तिभिः सदा नः। नीवेवामरक्षसं मनीषां सोममिन्द्राय वरुणाय जुह्वत्। घृतप्राचीनामुभजनदेवीं त्वानो रामन्मनुष्यतामधीये। श्रद्धं देवाभूते बहूते अध्वजेषु दिव्यवः पतन्ति। युवन्तान्निन्द्रावरुणापमित्रान् भरं बलादः सर्वाभिषूचः। आपस्तिद्भिः स्वयसस्वरस्तु देवीरिन्द्रं वरुणं देवसाधुः। वृष्टिरन्यो धारयति प्रवित्रा वृत्राण्यन्यो अप्रतीरिहन्ति। सुक्रतर्विदधिरसुहोताजादित्यसवरावां नमस्वान्। आववर्तदवसेवां भविष्मानहरित्रसोविषाय प्रयस्वान्। इयमिन्द्रं वरुणमष्टमेघे प्रावत्लोकेतनयेतुजाना। रत्नासो देववीतिङ्गमेव यूयं पात स्वस्तिभिः सदा नः। धीरात्मस्य महिलाजनों दिव्यस्वस्तं भरोदसीति दुर्वी। प्रमाकामृष्वन्नोरुते बृहन्तं नक्षत्रं पप्रथच्च भूम। उदस्वया तन्वा संवदेकदान्वा अन्तर्वरुणे भुवानि। किं मे हव्यमृणानो युवे कदा वृणीतं सुमना अभिख्यम्। च्छेदतेनो वरुणधिदृक्षूपो ये विचिकितुषो विवृक्षम्। समानमिन्मे कहयस्तिलाभयं फलुभ्यं वरुणो वृणीते। नागादवरुणज्येष्ठं यत्सोतारञ्जिघान्तसिदघायम् रतं मे वोचो दूरभस्वधावो वत्वानेनानमसा दुरहीयाम् अवद्रुग्धानि विद्याशयानो भया भयं च कृमातनूभिः अवराजन् पशुर्भन्नतायं सृजाभत्सन्नयान्नोपसिष्ठम् न सस्वो रक्षो वरुणनिर्विस्तारामन्यर्विभीतगो अचित्तिः अस्तिज्यायान् करीयसौ भागे स्वप्नस्थने प्रयोगा अरं दासो न मीरुषे करान्यहं देवाजभूर्नयेनागाः अचेतयदचितो देवो अर्यो वृक्षं राजे कवितरोजुनाति अयं सुदुभ्यं वर्णस्वधामो हृदिस्थो बहुपसृतस्थितस्तु क्षेमेतमुयोगे नो अस्तु यूयं पात स्वस्तिभिः सदा नः। तथो वरुणः सूर्याय प्राणां दिशमुद्रिया नदीनाम् सर्गो न सृष्टो अर्वतीर्वृतायं चकार महीरमणीरभ्यः आत्मा देवासोरनावीनोत्सन्नभोरनिर्वाशमान् अन्तर्महीबृहती रोदसी मे विश्वा ते धाम वरुणप्रियाणि परिस्वतो वरुणस्य स्मदिष्टा उभे पश्यन्ति रोदसी स्मे दावानः कवयो यज्ञधीराः प्रचेतसोदयं तमन्म उपाद मे वरुणो मे धीरायत्रिसप्तनामाभ्या विद्वान् पदस्य गुह्यानवोषद्युगायभिप्रभुपराय शिक्षम् तिस्रोऽद्यावोलीला अन्तरस्मिन् तिस्रो भूमिर्वराष्ट्रद्विधानाः राजावरुणश्चक्रयेनं दिविप्रेङ्खं हिरण्यं शुभेऽहम् अवसिन्धं वरुणोद्यौरीवस्ताद्रतो न श्वेतो मृगस्तु विष्मान् वीरं रजतो विमानस्वभारक्षत्रस्वतो अस्यादा यो मृळयादिनकृपेजानो वयं स्यामवरुणे अनागाः अनुग्रहाण्यदीतेर्गृहन्तो यूयं पात स्वस्तिभिः सदा प्रसुन्ध्यवां वरुणाय प्रेष्ठां वसिष्ठवीरुषे भरस्व यदि शङ्करते यत्नं सहस्रामहं विरणं बृहन्तम् अधात्मस्य सन्दृशं जगन्वानग्नेरणीकं वरुणस्य मंसि स्वार्यरस्मन्नधिपाहु अङ्गो विमामवर्धुषये नियात् आयद्रुहावरुणस्य नामं प्रयत्समुद्रवीरया भवध्यम् अधियदपांस्वभिस्तरावप्रेक्षैक्षयावहै शुभेकम् वसिष्ठं भवरुणो नाव्याधाऋषिं जगारस्वपामहोभिः सोदारं विप्रस्तुतिनत्वे अह्नां यान्नुद्यावस्तरन्यादुदाः वा अत्यानीनौ सख्या बभूवः निहन्तं बाणं वर्णस्वधावः सहस्रद्वारं जरमा गृहन्ते वर्णप्रियस्य मामागांसि मादयेन स्वनन्तो दक्षिणभुजे मयज्येष्ठावित्रस्तु भूतम् ध्रुवासुक्षिरक्षियं भोग्या अस्मत्पाशमोचत् अपोवन्वाराजीतेरुपस्थाद्यूयं पादस्वस्तिभिः गोर्वर्णमृण्मयं गृहं राजन्नहङ्गमम् सुक्षत्वमृणय विप्रस्फुरणमेव अद्रिवः सुक्षत्वमृणय तत्तः समहदीनता प्रदीपं जगमासुते सुक्षत्वमृणय आं मध्ये तस्तिवां संकृष्णाविदज्जरितारम् सुक्षत्वमृणय यत्किञ्चेदं वरुणदैवेदनेभिद्रोहं मनुष्या आस्तरामसि अतियत्तवधर्माय देवरीरिषः हरीरयासुजयोदग्रे बहवायो याह्यच्छाविपादस्यान्धसोदाय ईशानाय प्रभुरिं यसारक्षुतिं सोमं सुचिभास्तुभ्यं वायो शृणोषितं मर्त्येषु प्रशस्तं जातो जातो जायते भाग्यस्य दानेन यज्ञपूरो दर्शीने राजे देवी धिषणाधादिदेवम् अधवायं नियुतस्तस्य तस्वाश्वेतं वसुधितिं निरेके उच्छन्नुषसस्विनाहरिप्राज्योतिर्विविधुर्दीध्यानाः गव्यन्तिरोर्वमुषिजोरिवौरस्ते रावणप्रतिवः तेन मनसादीध्यानास्येन युक्ता सक्रतूनामहन्ति इन्द्रवायुवीरवाहं रथं वामीशानयोरभिवृक्षस्वदन्ते ईशानासो ये दधते स्वं नोभिरस्वेभिर्वसुभिर्हिरण्यैः इन्द्रवायुसूरयो विष्णुमायुर्वद्भिर्वीरैः प्रदानासुदह्योः अर्वन्तोनस्रवसो भिक्षमाणा इन्द्रवायुदुष्टभिर्वसिष्ठाः आजयन्तस्वदेहुवेमयुगयमानस्वस्तिभिः देवाजवेमनवेपाधिराजावासयं रसं सूर्येण। दूतानतभाय गोपामासस्य पाथस्य पूर्वीः इन्द्रवायुर्विजानामार्दीकमीट्टे सुमितं जीवो अन्नान्वयवृधस्तु मेधास्वेतस्येदक्तिजियतामभिश्रीः सेवायवे समानसोमितस्त्वर्विश्वेन्नरस्वपत्यानि चक्रुः यावत्तरस्तन्वो यावतो शुचिं सोमं शुचिपापादमस्यैन्द्रवायु सदनं बर्हिरेदम् युवानानियुतस्पार्हवीरा इन्द्रवायु सरथं जातवर्वाक् इदं विभाप्रभेदं मध्वो अग्रमथ प्रीणानाविवो मुक्तमस्मे यां शतं नियुतो या सहस्रमिन्द्रवायु विश्ववारास्वदनं ते आभिर्यातं सुविदत्राभिरर्वातं नरा प्रविभृतस्य मध्वाः अर्वं दोनश्रवसोभिक्षमाणा इन्द्रवायोर्वसिष्ठाः आदयन्तस्वसे हुवेमयूयं पातस्वस्तिभिः सदा नः आवायो भूषद्विपापनः सहस्रं ते नीतो विश्ववार उपो ते अन्धोपद्यमयाम्यस्य देवदधिते पूर्वपेयम् प्रसोता जीरो अध्वरेष्वस्थात् सोममिन्द्राय वायवे पिबध्यै प्रयद्वां मध्वो अग्र्यं भरन्त्यध्वर्यवो देवयन्तः सजीभिः प्रयाभिर्यासीदास्तां समच्छा निजिद्भिर्वायविष्टये दुरोमे इन्द्रोऽयं सुभोजसंयुगस्वनिवीरङ्गभ्रमस्वयं चराधाः ये वायव इन्द्रमादनासा देवासो निरोधनासो अर्यः धन्तो वृत्तानि सूतिभिष्टावदासत्वांसो युधानुधीरमितान् आनो नियुद्भिः सदनीभिरध्वरं सहस्रिणीभिरुपयाहि यज्ञम् आयो अस्मिन् समने मादयस्व यूयं पादस्वस्तिभिः सदा नः वृत्तहनायुषेधाम् उभायां सुखवाजोहवीमितावाजं सद्यभूषते ज्येष्ठा आसानसीतवसानाहि भूतं जातं प्रजातवदासु सुवांसा क्षयन्तौ रायो यवसस्य भूरेः कृन्तं वाजस्य स्थवीरस्य घृष्वेः मुको हयद्विदनं वाजिनो गुर्दीभिर्विप्राप्रमतिविच्छमानाः अर्वन्तो न काष्ठां नक्षमाणा इन्द्राग्नियोऽवतो नरस्ते। गीर्भिर्विप्रः प्रमतिमिच्छमान ईट्टे रयिं यशसं पूर्वभाजम्। इन्द्राग्ने वृत्रहणा सुभद्रा प्रणो नव्येभिस्तिरतं देष्णैः। संयन्महीमि गती स्पर्धमानेन नोरुजासूरसायतैते। अदेवयं विदधे देवयुभिः सत्राहतं सोमसुराजनेन। इमां गुरुसोमसुतिमुपनयेन्द्राग्नी सौमनसाय यातम्। यो सिद्धिकारिमह्नाशे अस्मानां सस्वद्भिर्ववृतीयवाजैः। सो अग्नयेना नमसा समिद्धोच्छा मित्रं वरुणमिन्द्रं बोधेः। यत्सीमागश्च कृमा तत्तु मृगतदर्यमादितिः एताग्नासुधानासयिष्येर्युवोऽसदाभ्यस्यामवाजान्। येन्द्रो नो विष्णुर्वरदः परिख्यन् यूयं पात स्वस्तिभिः सदा नः। वामस्य मन्वान इन्द्राग्नि पूर्यस्तुतिः अभ्रादृष्टिरिवाजिनि। सुहृदं जनितुर्हवमिन्द्राग्निवनतं गिराः। ईशानाभिप्यतं धियाः। पद्माय नो नरेन्द्राग्निमाभिशस्तये। मानोरीरधतं निदे। इन्द्रे अज्ञानमो बृहत्सु व्यक्तिमेरयामहे। धियाधेनावस्यवाः। ताहिरस्वं दयीरतयित्था विप्रासभूतये। सबाधो वाजसातये। तां गीर्भिर्विपन्यवः प्रयस्वन्तो हवामहे। मेधसादासनिष्यवाः। इन्द्राग्ने अवसागतमस्मभ्यं दर्शनीसः। मानो दुःसंस ईशत। नागस्य नो अरारुणो सोऽस्तिः प्रणन्मर्त्यस्य। इन्द्राग्ने शर्म यच्छतम्। गोमद्धिरण्यवद्वसु यद्वामस्वावधीमहे। इन्द्राग्ने तद्वनेमहि। यत्सोमासुरेण इन्द्राग्नी अजोहवुः। सप्तीवन्तासपर्यवाः। मुक्तेभिर्वृत्रहं तमायामन्दानाशिता गिरा। आङ्गूलैराविवासतः। ताविदृशं संवर्त्यं दुर्विद्वांसं रक्षस्विनम्। आभोगं हन्मनाहतमुदधिं हन्मनाहतम्। అమ్మ దయ ఉంటే అన్నీ ఉన్నట్టే. శ్రీ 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 లలితా త్రిపుర సుందరి పీఠం సింహాచలం.